यावतीर्वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्नाश्लीलं कीर्तयेदेता एव देवताः प्रीणाति। अथ दीपं प्रज्वाल्य भूदेवदेवीरूपस्त्वं कर्मसाक्षीह विघ्नकृत् यावत् पूजां करिष्येऽहं तावत् त्वं सुस्थिरो भव। ॐ अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनं सुवर्णवर्णमललं समिद्धं विश्वतोमुखम्। ॐ अग्निनाग्निः समिध्यते कविर्गृहपातिर्युवा हव्यवाड्जुह्वाः स्यः विज्योतिषा बृहदाभाः जग्निराविर्विश्वाः निगृणते महित्वा प्रादेवेर्मायाः साहते दुरेवाश्वशेते शृङ्गे रक्षासे विनिक्षे चत्वारि शृङ्गात्रयोः अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बुद्धो वृषभोरोरवीति महादेवो मर्त्याङ् अविवेश। ॐ इति दीपं प्रज्वाल्य